नमस्ते तुभ्यं इदं मा वरुणार्चना संविमया परमदेवा पुरामृतरसप्रियः अनुज्ञादेहि देवेश परिवारार्चनाय मे। ॐ ब्रह्मणे तजज्वामणे हृदयाय नमः, विष्णवे तजज्वामणे शिरसि स्वाहा, रुद्राय तजज्वामणे शिखाय वषट्कारः, ॐ विष्णवे तजज्वामणे हनामितरहुं, अग्नये तजज्वामणे नेत्राभ्यं वषट्, सर्वाय तजज्वामणे हस्त्राय फटः। ଓମ୍ ଅଭିଷ୍ଟ ସିଦ୍ଧି ଦେବ ଶରଣାଗତ ପାଳକ, ଭକ୍ତ୍ୟା ସମର୍ପୟେ ତୁଭ୍ୟଂ ପ୍ରଥମ ବର୍ଣ୍ଣାର୍ଚନେ ତତ ଦ୍ୱିତୀୟ ବର୍ଣ୍ଣେ। ॐ छायाय नमः, संज्ञाय नमः, सन्ध्याय नमः, विद्युताय नमः, चपलाय नमः, उल्लेखाय नमः, अमोघाय नमः, अर्घ्य स्वाहा, गन्धो नमः, पुष्पाणि भूषटाः। ଅଭିଷ୍ଟ ସିଦ୍ଧି ଦେବ ଶରଣାଗତ ପାଳକ, ଭକ୍ତ୍ୟା ସମର୍ପୟେ ତୁଭ୍ୟଂ ଦ୍ୱିତୀୟ ବର୍ଣ୍ଣାର୍ଚନେ। तृतीयावर्ण्य ॐ भूर्भुवः स्वः क्षामां चन्द्राय नमः, भूमिपुत्राय नमः, चन्द्रपुत्राय नमः, देवगुरवे नमः, दैत्यगुरवे नमः, सूर्यपुत्राय नमः, सिंहकेयाय नमः, ब्रह्मपुत्राय नमः, हरिं भूषटाः। ଅଭିଷ୍ଟ ସିଦ୍ଧି ଦେବ ଶରଣାଗତ ପାଳକ, ଭକ୍ତ୍ୟା ସମର୍ପୟେ ତୁଭ୍ୟଂ ତୃତୀୟ ବର୍ଣ୍ଣାର୍ଚନେ ଚତୁର୍ଥା ବର୍ଣ୍ଣେ। बालखिलेभ्यो नमः, वसिष्ठाय नमः, गौतमाय नमः, कश्यपाय नमः, भरद्वाजाय नमः, ॐ भण्डकाय नमः, अर्घ्य स्वाहा, गन्धो नमः।